श्रीमद्भगवद्गीता अथ एकादशो विश्वरूपदर्शनयोगः अर्जुन उवाच मदनुग्रहाय परमम्ध्यात्मसञ्मितम् यत्त्वयोक्तम् वचस्तेन विगतो मम वाव्यताना सुरौ नितरसोमया तत्र कालपत्राक्ष महात्म्यमपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानम् परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमा मन्यसे यदि मया द्रष्टुमिति प्रभो योगेश्वरतो मे त्वं दर्शयात्मानमव्य पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णान्तीनि च पश्चादित्यान् वसून् रुद्रान् अश्विनौ मरुतः सता बहून्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारत इहैकस्तं जगत्कृष्णं पश्चाद्य सचराचरं मम देहे गुडाकेशा यश्चान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरं सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेन वक्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् युधम् दिव्यमानाम्बरधरम् दिव्यगन्धानुलेपनम् सर्वाशल्यमयम् देवम् अनन्तम् विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा भासस्तस्य महात्मनः तत्रैकस्थम् जगत्कृष्णम् विभक्तमनेकधा अपश्यद्देवस्य शरीरे धनञ्जयः प्रणम्य शिरसा देवम् कृताञ्जलिरभाषता अर्जुन उवाच पश्यामि देवास्तव देवदेवे सर्वान् तथा भूतविशेषसङ्घान् ब्रह्माणमीशं कमलासनस्थं ऋषिं च सर्वानुरकां च लिङ्गान् अनेकबाहोदरवत्रनेत्रं पश्यामि त्वां सर्वतोऽनन्दरूपं नाकं न मध्यं न पुनः

स्वतेजसा विश्वमिदं तपन्दं या वायैकेन दिशश्च सर्वाः रूपमुग्रं च वेदं लोकत्रयं प्रव्यदितं महात्मन् अमीहित्वां सुरसङ्घापिशन्ति प्राञ्जलयो गृणन्ति ङ्गा स्तुवन्ति त्वां सुलाभिः रुदादित्या वसवो ये च साध्याः विश्वेष्णौ मरुतश्च गन्धर्वयक्षासुरसिद्धसङ्गाः विषन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रम् हो बहु बाहुरुकारम् बहुदरं बहुदं श्राकरालम् दृष्ट्वा लोका प्रव्यदिता सखाहम्पृशम् दीप्तमनेकवर्णम् याताननम् दीप्तविशालनेत्रम् दृष्ट्वा हि त्वां प्रव्यदितान्तरात्मा धृतिम् न विन्दामि शमं च विष्णो दर्षा करालानि च ते मुखानि दृष्ट्वैव काला न न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवास अमी चत्वाञ्झुलराष्ट्रस्य पुत्रा सर्वे सहैवावनिपालसङ्घैः भीष्मो द्रोणसूतपुत्र सहादौ त्वरमाणा विशन्ति रक्षाकरालानि भयानकानि ये चेद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यदा नदीनां बहवोम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा नरलोकवीरा विशन्ति वक्त्राणि ज्वलन्ति यथा प्रदीप्तम् ज्वलनम् पतङ्ग्वा विशन्ति नाशाय समृद्धवेगा तथैव नाशाय विशसति लोका कवापि वक्त्राणि समृद्धबेगा समानः समन्ता लोकान् समग्रान् वदने ज्वलद्भिः ते जोभिरापूर्य समग्रम् ख्याहिमेको भवानुग्ररूपः नमोऽस्तु ते देववर प्रसीदा विज्ञातुमिच्छामि भवन्तमाद्यम् न हि न तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि प्रवृत्तः प्रवृता न भविष्यन्ति सर्वे एव स्थिता प्रत्यनि तस्मात् त्वमुत्तिष्ठय शोलभस्व जित्वा शत्रून् भूत्वा समृद्धम् पूर्वमेव निमित्तमात्रम् भवसाचिन् द्रोणञ्च भीष्मञ्च जयद्रथं च कर्णम् तथा ज्ञानपि योधवीरान् मया हतां सञ्जयिमा व्यतिष्ठा युद्ध स्वजेता शिरणे सपत्नान् सञ्जय उवाच एतत् श्रुत्वा वचनम् केशवस्य नमस्कृत्वा भूय एवाह कृष्णम् जगद्गतम् भीतभीत प्रणम्यवाची ताने प्रकीर्त्या जगत् प्रदिशन्त्यनुरजते च तां सि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गा तस्मा च तेन महात्मन् ब्रह्मणोऽप्याधिकर्ते अनन्तदेवेश जगन्निवास त्वमक्षरं सदतरं त्वमादिदेवः पुरुष पुराणः त्वमस्य विश्वस्य परं निधानं वेत्तासि वेद्यं च परं च धाम त्वया ततं विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रजामहश्च नमो नमस्ते तु सुसहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्साधस्ते नमोऽ ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि करोषि सर्वः सखेति मत्वा प्रसभं यदुक्तम् हे कृष्ण हे यादव हे सचेते अजानता महिमानं प्रवेदं मया प्रमादात् प्रणये अवापि यच्च वहासा तमसत्कृतोऽसि विहारशय्यासन भोजनेषु एको तवाप्यच्युत तत्समक्षं रक्षामये त्वामहमप्रमेयम् हि <Sess> <Sess> लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान्धिकरोतु्यः लोकत्रयेभ्यत्रैव प्रभावा तस्मात् प्रणम्यसादये त्वामहमीष बीजं देव पुत्रस्य सखेव सख्युः प्रियप्रियाया सतिदेव सोढुम् पूर्वं विषयोऽस्मि दृष्ट्वा वयेन च मनो मे तदेव मे दर्शय देवरूपं प्रसीदेवेश जगन्निवास विरीकिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रभावो भव विश्वमूर्ते भगवानुवाच मया प्रसन्नेन न तवाजुनेदम् रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाध्यं यन्मे त्वदन्येन पूर्वंग्रैः एवं सुदेव सकरोपं दर्शयामास भूयः आश्वासयामास च कीतनेन भूत्वा पुनः सौम्यमपुर्महात्मा अर्जुन उवाच दृष्वेदं मानुषं रूपम् तव सौम्यं जनार्दन इदानीमस्य वृत्तः सचेता प्रकृतिं गतः भगवानुवाच दुदुर्दर्शनमिदम् रूपम् पृष्टवानसिनः नाहम् वेदैर्न तपसा शक्य एवमि द्रष्टुम् दृष्टवानसि मां यथा भक्त्या शक्या अमेवं विलोचना ज्ञातुम गष्ट्वा जगत्येना प्रमेष्यन् च परन्तप मत्कर्म नरमह परमह मत्पक्क संगवर्द्धितः निर्वैराग सर्वेषु यस्मामेति पाण्डव पा, औ तत्सदी श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्री कृष्णार्जन संवादे विश्वरूप दर्शनयो गो नामा एकादशो अध्यायः